<onsieur> <प्राग> सप्टेंबर दोन हजार चोवीस रोजी स्वर्गीय वामनरावजी श्यामरावजी गोळे यांच्या स्मृतीपित्यर्थ मान्य श्री श्रीमती मालाताई वामनरावजी गोळे यांच्याकडून निराधार निराशित बेगर प्रभूजींना भोजन सेवा दिली जात आहे त्याबद्दल गोळे परिवारांचे मनापासून आभार हिंद जय काढजे ब्रह्मार्पणम् ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्मसमाधिना अहं वैश्वानरो भूत्वा प्राणी प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् ब्रह्मार्पणम् ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्मसमाधिना अहं वैश्वानरो भूत्वा श्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् ब्रह्मार्पणं ब्रह्म ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना अहं वैश्वानरो